कवि भारा तांबे रिका रिकामे मधुघट ही कविता संस्कृत मध्य सादर करीत आहे कविते शीर्षक आहे रिक्ता मधुघटा मधुबं छखे परम मधुघट विरलम ननुमे गृहम मामक सखे परम सरसिषपात्रैरद्य यावत् पायितपूर्वं नो मधुकर्षित् सेवाचरितं मनसि कृत्य तत् सेवाचरितं मनसि कृत्य तत् मा कुरु कोपं कुरुदयां परं मधुवाञ्छसि मामकसखे परम् एकमेव सविधे पात्रं पयसा पूर्णं नैवेद्यार्थं गृहाङ्गणेमि कुरबकपुष्पम् ईशकृते रक्षामि सुचिरं मधुवाञ्चसि सखे परम् जनान्तिकं यद्युवयुवतीनां ललितकूजनम् वृक्षलतानां मर्म चेत् संसाराणां कुरु मधुकर्षणे मयि बलं मधु वाञ्छसि मां कसखे परम् क्रान्तर्क्रान्तं मित्रदीनं सन्ध्याछाया भीतं हृदयं सदो मधु कुतो विधानम् अधुना नेत्रे परितिरं मधुवाञ्छसि मामक सखे परं मधुघटविरलं ननु मे गृहं मामक सखे पर